भागते नैवैनं प्रणीते ब्राह्मणादिशे उद्धरेत् ब्राह्मणो वै सर्वा देवता सर्वापि देवैनं देवताभिरुद्धरति यावदैर्वै देवतास्ताः सर्वा वेदविधि ब्राह्मणे वसन्ति तस्मात् ब्राह्मणेभ्यो वेदविद्यादिवेदि नमस्कुर्यान्नास्तेन कीर्तयेता एव देवता प्रीणाति अनन्तरायाय सर्वस्तोम धामेश्वरीं दासी भूत समस्त देव वनितां लोकैक दीपांकुरां श्रीमन् मंदु कटाक्ष लब्ध विभवत् ब्रह्मेंद्र गंगाधरां त्वां त्रैलोक्य कुटुंबिनीयं सरसिजां वंदे అసలైన తొలి వెలుగు. ఫాలో వాట్సాప్ @తొలి వెలుగు official.